हरि ओम वाचामेन्द्रियेण विषवसन्तमृतूनां प्रीणामि समाप्रेतः प्रीणातु ग्रीष्ममृतूनां प्रीणामि समाप्रेतः प्रीणातु वर्षा ऋतूनां प्रीणामि तामा प्रेताः प्रीणन्तु शरदमृतूनां प्रीणामि सामा प्रीता प्रीणातु हेमन्तशिशिरावृतूनां प्रीणामि तौमा प्रीतौ प्रीणेतामग्निशोमयो रहं देव यज्जया चक्षुष्मान् भूयासमग्नेरहं देव यज्जया अन्नादो भूयासं दब्धिः ओम ये वैनं देवतेज्यमाना भूत्यायं देवसीयां भवति संवत्सरस्य परस्तादग्नये व्रतपतये पुरोडासमष्टाकपालं निर्वपेत् संवत्सरमेवैनं वृत्रं जघ्निवागं समग्निर्व्रतपतिर्व्रतमालं भजति ततोऽधिकामं जजेत शतमानं भवति शतायुः पुरुषस्य तेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति।